शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानां एकदन्तमुपास्महे वागीशाद्यास्सु मनसा सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्याः स्युः तं नमामि गजाननं शारदा शारदाम्बोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात् ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं वाल्मीकेर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादं को न याति परां गतिं यः पिबन् सततं रामचरितामृतसागरम् अतृप्तं मुनिं वन्दे प्राचेतसमकल्मषम् ओष्पदीकृतवारासिं असकीकृतराक्षसं रामाय नमःमालारत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशम् अक्षहन्तारं वन्दे लङ्काभयङ्करम् आमिषीकृतमार्ताण्डं गोष्पदीकृतसागरं तृणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहम् उल्लङ्घ्य सिन्धोः सलिलं सलीलं यस्सोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमणीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि वैदेही सहितं सुरुद्रमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं वरदादिभिः परिवृतं रामं भजे श्यामलं वामे भूमिसुता पुरश्च हनुमान् पश्चात् सुमित्रासुतः शत्रुघ्नो भरतश्च पार्श्वदलयोः वायव्यादिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान् मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामलं माता रामो मत्पिता रामभद्रो भ्राता रामो मत्सखा राघवेशः सर्वस्वं मे रामचन्द्रो दयालुः नान्यं देवं नैव जाने न जाने नमोऽस्तु रामाय सलक्ष्मणाय देव्ये च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्क मरुद्गणेभ्यः श्रीगुरुभ्यो नमः हरिः ओम् अथ राजा समृद्धार्धः सुग्रीवः प्लवगेश्वरः उवाच नरशार्दूलं रामं परबलार्दनम् आगता विनिविष्टाश्च बलिनः कामरूपिणः वानरा वारणेन्द्राभा ये मद्विषयवासिनः त इमे बहुविक्रान्तैः हरिभिर्भीमविक्रमैः आगता वानरा घोरा दैत्यदानवसन्निभाः ख्यातकर्मा पदानाश्च बलवन्तो चितक्लमाः पराक्रमेषु विख्याता व्यवसायेषु चोत्तमाः पृथिव्यम्बुचरारामा नानानगनिवासिनः कोट्यग्रस इमे प्रास्ता वानरास्तव किङ्कराः निदेशवर्तिनः सर्वे गुरुहिते रताः अभिप्रेतम् अनुष्ठातुं तव लक्ष्यन्त्यरिन्दमा त इमे बाहुसहस्रैः अनीकैर्भीमविक्रमैः यन्मन्यसे नरव्याघ्र प्राप्तकालं तदुच्यताम् त्वत्सैन्यं त्वद्वसे युक्तम् आज्ञापयितुमर्हसि काममेषाम् इदं कार्यं विदितं मम तत्त्वतः तथापि तु यथा तत्त्वम् आज्ञापयितुमर्हसि इति ब्रुवाणं सुग्रीवं रामो दशरथात्मजः बाहुभ्यां परिष्वज्य इदं वचनमब्रवीत् ज्ञायतां मम वैदेही यदि जीवति वा न वा स च देशो महाप्राज्ञा यस्मिन् वसति रावणः आदिगम्यतु वैदेहीं निलयं रावणस्य च प्राप्तकालं विधास्यामि तस्मिन् काले सह त्वया नाहमस्मिन् प्रभुः कार्ये वानरे स न लक्ष्मणः त्वमस्य हेतुः कार्यस्य प्रभुश्च प्लवगेश्वरः त्वमेवाज्ञापय विभो मम कार्यविनिश्चयं त्वं हि जानासि यत्कार्यं मम वीरन संशयः
सुहृद्वितीयो विक्रान्तः प्राज्ञः कालविशेषवितु भवानस्मद्दिते युक्तः सुकृतार्धोऽर्धवित्तमः एवमुक्तस्तु सुग्रीवो विनतं नामयूथपम् अब्रवीद्रामसान्निध्ये लक्ष्मणस्य च धीमतः शैलाभं मेघनिर्घोषम् ऊर्जितं प्लवगेश्वरः सोमसूर्यनिभैः सार्धं वानरैर्वानरोत्तमा देशकालनयैर्युक्तः कार्याकार्यविनिश्चये वृतः शतसहस्रेण वानराणां तरस्विनाम् अधिगच्छदिशं पूर्वां सशैलवनकाननाम् तत्र सीताञ्च वैदेहीं निलयं रामणस्य च मार्गध्वं गिरिशृङ्गेषु वनेषु च नदीषु च नदीं भागीरथीं रम्यां सरयूं कौशिकीं तथा कालिन्दीं यमुनां रम्यां यामुनं च महागिरिं सरस्वतीं च सिन्धुं च शोनं मणिनिबोधकं महीं कालमहीं चैव शैलकाननशोभितां ब्रह्ममालान् विदेहांश्च मालवान् काशिकोपलान् मागधांश्च महाग्रामान् पुण्ड्रान् वङ्गांस्तथैव च पत्तनं कोशकाराणां भूमिं च रजताकरां सर्वमेतद्विचेतव्यं मार्गयद्भिस्ततः रामस्य दयितां भार्यां सीतां दशरथश्नुषां समुद्रम् अवगाढांश्च पर्वतान् पत्तनानि च सुन्दरस्य च ये कोटिं संसृताः केचिदायताम् कर्णप्रावरणाश्चैव तथा चाप्योष्टकर्णकाः घोरलोहमुखाश्चैव जननाश्चैकपादकाः अक्षया बलवन्तश्च पुरुषाः पुरुषादकाः किराताः कर्णचूडाश्च हेमाङ्गाः प्रियदर्शनाः आममीनासनास्तत्र किराता द्वीपवासिनः अन्तर्जलचराघोरा नरव्याघ्रा इति श्रुताः एतेषाम् आलयाः सर्वे विचेयाः काननौकसः गिरिभिर्ये च गम्यन्ते प्लवेन च रत्नवन्तं यवद्वीपं सप्तराज्योपशोभितं सुवर्णरूप्यकं चैव सुवर्णाकरमण्डितं यवद्वीपम् अतिक्रम्य शिशिरो नाम पर्वतः दिवं स्पृशति शृङ्गेन देवदानवसेवितः एतेषां गिरिदुर्गेषु प्रपातेषु वनेषु च मार्गध्वं सहिताः सर्वे रामपत्नीं यशस्विनीं ततो रक्तजलं शोनं आगाधं शीघ्रगामिनं गत्वा पारं समुद्रस्य सिद्धचारणसेवितं तस्य तीर्थेषु रम्येषु विचित्रेषु वनेषु च रावणः सह वैदेह्या मार्गितव्यस्ततस्तसः पर्वतप्रभवा नद्यः सुरम्या बहुनिष्कुटाः मार्गितव्यादरीमन्तः पर्वताश्च वनानि च ततः समुद्रद्वीपांश्च सुभीमान् द्रष्टुमर्हता ऊर्मिमन्तं समुद्रं च क्रोशं तम् अनिलोद्धतं तत्रासुरा महाकायाः छायां गृह्णन्ति नित्यशः ब्रह्मणा समनुज्ञाता दीर्घकालं बुभुक्षिताः तं कालमेघप्रतिमं महोरगनिषेवितम् अभिगम्य महानादं तीर्थेनैव सुमहोदधिं ततो रक्तजलं भीमं लोहितं नाम सागरं गताद्रक्षत तां चैव बृहतीं कूटसाल्मलीं गृहञ्च वैनतेयस्य नानारत्नविभूषितं तत्र कैलाससङ्गासं विहितं विश्वकर्मणा तत्र शैलनिभा भीमा मम्देहा नाम रक्षसाः शैलशृङ्गेषु लम्बन्ते नानारूपा भयावहाः ते पतन्ति जले नित्यं सूर्यस्योदयनं प्रति विहता ब्रह्मतेजोभिः हनिराक्षसाः भीतस्ताश्च सूर्येण लम्बन्ते स्म पुनः पुनः ततः पाण्डुरमेघाभं क्षीरोदं नाम सागरं गताद्रक्षध दुर्दर्शा मुक्ताहारमिवोर्मिभिः तस्य मध्ये महान् स्वेषा ऋषभो नाम पर्वतः दिव्यगन्धैः कुसुमितैः राजतैश्च नगैर्वृतः सरश्च राजतैः पद्मैः जलितैर्हेम केसरैः नाम्ना सुदर्शनं नाम राजहंसैः समाकुलं
विबुधाश्चारणा यक्षाः किन्नराः साप्सरो गणाः हृष्टाः समभिगच्छन्ति नलिनीं तां रिरंसवः क्षीरोदं समतिक्रम्य ततो द्रक्षथवानराः जलोदं सागरश्रेष्ठं सर्वभूतभयावहं तत्र तत्कोपजं तेजः कृतं हयमुखं महत् अस्याहुस्तन्महावेगम् ओदनं सचराचरं तत्र विक्रोशतां नादो भूतानां सागरौकसाम् श्रूयते च समर्थानां दृष्ट्वा तद्बदमुखं स्वादूतस्योत्तरे देशे योजनानि त्रयोदश जातरोपशिलो नाम महान् कनकपर्वतः तत्र चन्द्रप्रतीकासम्पन्नकं धरणीधरं पद्मपत्रविशालाक्षं ततो द्रक्ष्यधवानराः आसीनं पर्वतस्याग्रे सर्वभूतनमस्कृतं सहस्रशिरसं देवम् अनन्तं नीलवाससं त्रिशिरा काञ्चनकेतुः तालस्तस्य महात्मनः स्थापितस्य पर्वतस्याग्रे विराजति सवेदिकः पूर्वस्यां दिशि निर्माणं कृतं तत् त्रिदशेश्वरैः ततः परं हेममयः श्रीमानुदयपर्वतः तस्य कोटिर्दिवं स्पृष्ट्वा शतयोजनमायत जातरूपमयी दिव्या विराजति सवेदिका सालैस्तालैस्तमालैश्च कर्णिकारैश्च पुष्पितैः जातरूपमयैर्दिव्यैः शोभते सूर्यसन्निभैः तत्र योजनविस्तारम् उच्छ्रितं दशयोजनं शृङ्गं सोमनसं नाम जातरूपमयं ध्रुवं तत्र पूर्वं पदं कृत्वा पुरा विष्णुस्त्रिविक्रमे द्वितीयं शिखरे मेरोः चकार पुरुषोत्तमः उत्तरेण परिक्रम्य जम्बूद्वीपं दिवाकरः दृश्यो भवति भूयिष्ठं शिखरं तन्मोहोच्छ्रयं तत्र वैखानसा नाम वालखिल्या महर्षयः प्रकाशमाना दृश्यन्ते सूर्यवर्णास्तपस्विनः अयं सुदर्शनो द्वीपः पुरो यस्य प्रकाशते यस्मिन् तेजश्च चक्षुश्च सर्वप्राणभृतामपि शैलस्य तस्य शृङ्गेषु कन्धरेषु वनेषु च रावणः सह वैदेह्या मार्गितव्यस्ततस्ततः काञ्चनस्य च शैलस्य सूर्यस्य च महात्मनः आविष्टा तेजसा सन्ध्या पूर्वा रक्ता प्रकाशते पूर्वमेतत्कृतं द्वारं पृथिव्या भुवनस्य च सूर्यस्योदयनं चैव पूर्वाह्येषा दिगुच्यते तस्य शैलस्य पृष्ठेषु निर्घरेषु गुहासु च रावणः सह वैदेह्या मार्गितव्यस्ततस्ततः ततः परमगम्या स्यात् दिक्पूर्वा धृतसावृता रहिता चन्द्रसूर्याभ्याम् अदृश्या तिमिरावृता शैलेषु तेषु सर्वेषु कन्दरेषु वनेषु च येन नोक्ता मया देशा विचेया तेषु जानकी एतावद्वानरैः शक्यं गन्तुं वानरपुङ्गवाः अभास्करम् अमर्यादं न जानीमस्ततः परम् अधिगम्य तु वैदेहीं निलयं रावणस्य च मासे पूर्णे निवर्तध्वम् उदयं प्राप्य पर्वतम् ऊर्ध्वं मासान्न वस्तव्यं वसन्वध्यो भवेन्मम सिद्धार्था सन्निवर्तध्वम् आदिगम्य च मैथिलीं महेन्द्रकान्तां वनशङ्गमण्डितां दिशं चरित्वा निपुणेन वानराः अवास्य सीतां रघुवंशज प्रियां ततो निवृत्ताः सुखिनो भविष्यथा इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 40 सर्गः। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पौत्रिणः धनाः सदनाः सन्तु जीवन्तु शरदां शतं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापातकनाशनं शृण्वन् रामायणं भक्त्या यःपादं पदमेव वा स याति ब्रह्मणस्थानं ब्रह्मणा पूज्यते सदा। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः। मंगलं कौसलेन्द्राय महनीयगुणाब्धये चक्रवर्तितनूजाय सार्वभौमाय मंगलं वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मंगलं विश्वामित्रान्तरंगाय मिथिलानगरीपते भाग्यानां परिपाकाय भव्यरूपाय मंगलं पितृभक्ताय सततं भ्रातृभिः सह सीतया नन्दिताखिललोकाय रामभद्राय मंगलं त्यक्तसाकेतवासाय चित्रकूटविहारिणे सेव्याय सर्वयमिवां धीरोदाराय मंगलं सौमित्रिणा च चाणक्या चापबाणासिधारिणे संसेव्या
సదా భక్త్యా స్వామినే మమ మంగళం దండకారణ్యవాసాయ ఖండితామరశత్రవే గృధ్రరాజాయ భక్తాయ ముక్తిదాయాస్తు మంగళం సాదరం శబరీదత్త ఫలమూలాభిలాషినే సౌలభ్య పరిపూర్ణాయ సత్వోద్ధృక్తాయ మంగళం హనుమత్ సమవేతాయ హరీసాభీష్టదాయనే వాలిప్రమదనాయాస్తు మహాధీరాయ మంగళం శ్రీమతే రఘువీరాయ సేతూల్లంఘిత చందవే చితరాక్షసరాజాయ రణధీరాయ మంగళం ఆసాద్యనగరీం దివ్యామభిషిక్తాయ సీతయా రాజాధిరాజరాజాయ రామభద్రాయ మంగళం మంగళాశాసనవైదే మదాచార్య పురోగమై సర్వైశ్చ పూర్వైరాచార్యై సత్కృతాయాస్తు మంగళం కాయేన వాచా మనసేంద్రియైర్వా బుద్ధ్యాత్మనా వా ప్రకృతే స్వభావాత్ కరోమి యద్యత్ సకలం పరస్మై నారాయణాయ సమర్పయామి యదక్షరపదభ్రష్టం మాత్రాహీనం చ యద్భవేత్ తత్సర్వం క్షమ్యతాం దేవ శ్రీరాఘవ నమోస్తుతే ఆత్మా త్వం క్షితిజామతి ప్రాణాశరీరం గృహం పూజాతే విషయోపభోగరచనా నిద్రా సమాధిస్థితి సంచార పదయో ప్రదక్షిణ విధి స్తోత్రాన్ని సర్వాగిరో యద్యత్కర్మ కరోమి తత్తదఖిలం రామాస్తుతే పూజనం ఏతత్పనం రామచంద్రార్పణమస్తు. సర్వే జనా సుఖినో భవంతు. మన ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. హరి ఓం.